श्री दशमहाविद्या स्तोत्र। पार्वत्युवाच। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षेधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच। दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनिसाधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिसाधनं मुक्तिसाधनं तौ प्रसाद्याद्देवेशि सर्वः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनिसिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्यां माद्यनाथप्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात्। स्तोत्रपाठाद्यशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्म साधनं क्रियासाधनकं भक्ति साधनं मुक्ति साधनं तौ प्रसाद्याद्देवेशि सर्वः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्ड विनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्यां माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्यशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्म साधनं क्रियासाधनकं भक्ति साधनं मुक्ति साधनं तौ प्रसाद्याद्देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्यां माद्यनाथप्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्यशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद् भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्म साधनं क्रियासाधनकं भक्ति साधनं मुक्ति साधनं तौ प्रसाद्याद्देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्यां माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्यशङ्करी। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद्भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षेधायकं। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच। दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं। शमशानसाधनं योनि साधनं ब्रह्म साधनं क्रियासाधनकं भक्ति साधनं मुक्ति साधनं। तौ प्रसाद्याद्देवेशि सर्वः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्यां। माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्यशङ्करी चतुर्दश्यां निशाभागे निशिभौमेऽष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः। नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरं। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्म साधनं क्रियासाधनकं भक्ति साधनं मुक्ति साधनं तौ प्रसाद्याद्देवेशि सर्वः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्यां माद्यनाथप्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पदमां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिपरं करं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्यां ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्यशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डी स्तपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धविद्या प्रकीर्तिताः।